अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्। अनन्तवासुकिं शेषं
पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं
शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा
एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम् अनन्तवासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रतक्षकं कालियां तथा एतानि नव नमामि नागणां च महात्मानम्